ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमुदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। ह्यः पाठितविषये कोऽपि सन्देहः अस्ति वा? नास्ति। अन्तिमा पङ्क्तिः एका अवशिष्टा अस्मिन् श्लोके। तेजो वारिमुदां यथा विनिमयः यत्र त्रिसर्गो मृषा। यथा इत्यस्ति, अतः तथा इति पूरणीयम्। तेजो वारिमुदां विनिमयः यथा तथा त्रिसर्गः इति। त्रिसर्गः यथा कथं भवति इत्यस्य दृष्टान्तरूपेण तेजो विनिमयः, वारिविनिमयः, मृदां विनिमयः इति त्रयाणां विनिमयः निरूपितः। यत्र त्रिसर्गो मृषा, अत्र किं ज्ञायते? यः कश्चन किमपि कर्म करोति चेत् तस्य प्रयोजनम् अस्तीति कर्म कृतवान् वा निष्प्रयोजनं कर्म कृतवान् वा इति प्रश्नः। परमात्मा जगज्जन्मादि करोति जगतः, तत् सप्रयोजनं वा निष्प्रयोजनं वा। यदि सप्रयोजनं स्यात् तर्हि अयं पूर्णः न भवेत्। यतः तत् प्रयोजनं यद् अभिलषितं वर्तते तत् तस्मिन् इदानीं नास्ति। इदानीं प्रयोजनं नास्ति, जगज्जन्मादिकरणेन प्रयोजनं प्राप्यते चेत् तर्हि तावत्पर्यन्तम् अयम् अपूर्णः इति जायते। तर्हि निष्प्रयोजनं जगज्जन्मादि करोति इति वक्तव्यम्। परन्तु यः प्रयोजनरहितं कर्म करोति सः मन्दः, प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते इत्यस्ति। तत्र परमात्मा निष्प्रयोजनं कर्म करोति इति चेत् उन्मत्तवत् भवेत् इति प्रश्नः। तत्र उत्तरं जगतः सृष्टिः सत्प्रयोजनं करोति चेत् अपूर्णत्वप्राप्तिः, निष्प्रयोजनं कर्म करोति चेत् मन्दत्वप्रसङ्गः। तर्हि कथं जगज्जन्मादि करोति इति प्रश्नः। तत्र उत्तरम् इदं सत्प्रयोजनम्, इदं सत्प्रयोजनं, निष्प्रयोजनं न। ननु तर्हि अपूर्णत्वप्राप्तिः इति चेत् प्रयोजनं स्वस्मै न अन्यस्मै प्रयोजनाय कर्म करोति। तथा च कर्मप्रयोजनं द्विविधा। किञ्चित् कर्म स्वप्रयोजनाय भवति, किञ्चित् कर्म परप्रयोजनाय भवति। तद्यथा स्वयम् अन्नं दत्त्वा स्वयं भुङ्क्ते। प्रथमतः समागतानां दीनानां भोजनं भवति, तदनन्तरं स्वस्य भोजनं भवति। तत्र दीनानां भोजनं एतेन एतस्य किं प्रयोजनमस्ति? तेषां प्रयोजनाय इदं कर्म सः करोति। ब्राह्मणभोजनं कारयति चेत् पुण्याय इति भवेत्। अत्र तु ये अन्नस्य क्षुधितं पात्रम् इत्यस्ति। ये क्षुधिताः, येषु क्षुधा वर्तते तेषां सर्वेषाम् अन्नपात्रता वर्तते, अन्नदानस्य पात्रत्वं वर्तते। अतः अन्नदानं क्रियते, तदनन्तरं स्वयं भुङ्क्ते। अत्र स्वयं भोजनं यत् क्रियते तत् स्वार्थाय, अन्येषां भोजनं यद् दीयते तत् परार्थाय इत्येवं स्थितिः। एवं परमात्मा जगतः सृष्टिं कुतः करोति? स्वात्मने न करोति, परन्तु येषां जीवानां जगति सृष्टिः भवेत् चेदेव तेषाम् आत्मसाधनं भवितुम् अर्हति, मोक्षसाधनं भवितुम् अर्हति। अतः तेषां साधनं ते कुर्वन्तु। दुःखम् अनुभूय सुखं च अनुभूय दुःखनिवृत्तये सुखप्राप्तये च अनेकानि कर्माणि कृत्वा ते तु मोक्षं प्राप्नुयुः। यथा एकः कृषिकः, कृषिकः नाम कृषीवलः, सः प्रथमतः क्षेत्रं कर्षति, हलेन कर्षति। कर्षणं कृत्वा तत्र मृत्पिण्डाः भवन्ति, तेषां सर्वेषां मृदां चूर्णीकरणं करोति। तदनन्तरं जलसेचनं करोति। तत्र गोदोहादि स्थापयति, गोब्बर तत्र गोदोहादि दोहदादि स्थापयति। तदनन्तरं तत्र बीजनिर्वपणं करोति।
बीजनिर्वपणानन्तरं यदा सस्यानि समागतानि तदा तत्र यदा धान्यकणाः भवन्ति वराहादयः भक्षणाय समायान्ति तदा एषः एव नानावेषं धृत्वा तद्रक्षणाय आगच्छति, तस्य रक्षणमपि करोति। अन्ते तस्य यदा धान्यस्य पक्वता भवति तदा तस्य छेदनं कृत्वा गृहं नयति, कणजे स्थापयति, नाम आगारे स्थापयति। तदनन्तरं यदा तस्य पुनः क्षेत्रकर्षणं कृत्वा मुष्टिपरिमितं धान्यं स्वीकृत्य पुनः तस्य आरोपणं करोति इति एकस्य कृषिकस्य कर्म भवति। तद्वत् परमात्मा धान्यसदृशाः भवन्ति जीवाः। धान्यस्य निर्वपणात् प्राक्, बीजावापात् प्राक् क्षेत्रस्य कर्षणादि कर्तव्यं खलु, तद्वत् पृथिव्यादि निर्माणं करोति। पृथिव्यादिक्षेत्रं निर्माय तत्र वायुः, जलम् एवम् अग्निः, एतस्य धान्यस्य पचनाय अग्निः इत्यादि जीवस्य जीवनाय यद्यदावश्यकं तत्सर्वं प्रथमतः स्थापयति। यथा क्षेत्रे फर्टिलैजर्स् स्थापयति खलु, तत्र दोहदादि स्थापयति, तद्वदत्रापि जलादिकं सर्वं निर्माय तदनन्तरं जीवचेतनं तस्य निर्वपति। जीवः यदा पक्वः भवति, तस्य साधनं यदा पक्वं भवति तदा संहारमपि करोति। यथा कृषिकः उत्पन्नस्य तस्य यदा पक्वता भवति तदा स्वयं विषवृक्षोपि संवर्ध्य स्वयं चेत्तुम् असाम्प्रतम् इत्यस्ति। विषवृक्षमपि स्वयं संवर्ध्य तस्य छेदनं न कर्तव्यम्, परन्तु कृषिकः स्वेनैव वर्धितान् वृक्षान् सर्वान् खण्डयति खलु, तद्वदेशः पक्वं चेतनं विनाशात् लयमपि करोति। एवं जन्मादि अस्य यतः इति एवं कृत्वा परमात्मा जगतः सृष्ट्यादिकं करोति। तस्य प्रयोजनं तावत् तत्र जीवानां, न तु एतस्मिन्। यः स्वार्थाय किञ्चित् कर्म करोति सः अल्पः, यः परार्थं कर्म करोति सः श्रेयस्वी, सः महान्। अयं परमात्मा परार्थं कर्म करोति। अत एव यत्र इति शब्दः बहु मुख्यः अत्र। यत्र त्रिसर्गो मृषा, केचन किं व्याख्यान्ति, त्रिसर्गः मृषा, त्रिविधसृष्टिरपि मिथ्या इति वदन्ति। मृषा शब्दस्य मिथ्या इत्यपि अर्थः अस्ति, निष्प्रयोजनम् इत्यपि अर्थः अस्ति। भित्त्वा मृषाश्रुः इति उत्तरत्र भागवते एव मृषा शब्दः निष्प्रयोजनं, प्रयोजनरहितम् इत्यर्थे प्रयुक्तः। अतः अत्र मृषा नाम मिथ्या इत्यर्थः न स्वीकर्तव्यः, प्रपञ्चस्य सत्यत्वस्य सर्वानुभवसिद्धत्वात्। अतः त्रिसर्गः यत्र मृषा, यत्र परमात्मनः विषये त्रिसर्गः त्रिविधसृष्टिरपि मृषा प्रयोजनरहिता, किन्तु जीवविषये सप्रयोजना इत्यर्थः। यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम्, स्वेन धाम्ना सदा निरस्तकुहकः वर्तते सः सत्यः, तं सत्यं परं धीमहि। कुहक इत्यस्य वञ्चनम् इत्यर्थः। अयं कुहकी इत्युक्ते वञ्चकः। निरस्तकुहकः नाम निरस्ताः कुहकाः यस्मिन् सः निरस्तकुहकः। तथा च यस्मिन् देवे सत्ये कुहकाः न सन्ति, वञ्चनानि न सन्ति, वञ्चकबुद्धिः नास्ति, प्रामाणिकः इत्यर्थः। निरस्तकुहकः नाम दोषरहितः, वञ्चनादिरहितः। अयम् अत्र सामान्यतः प्रपञ्चसत्यत्ववादिनः एवं व्याख्यान्ति। इदानीं यत्र त्रिसर्गो मृषा इत्यस्य केचन किं व्याख्यान्ति, अयं प्रपञ्चः मृषा मिथ्या इति व्याख्यान्ति। परन्तु यदि मिथ्या इति व्याख्यायते तर्हि निरस्तकुहकत्वं न घटते परमात्मने। यतः सत्यसृष्टौ अशक्ता हि मिथ्यासृष्टिं वितन्वते इति गारुडपुराणे एकं वाक्यम्। इदानीं कश्चन मेजिशियन् मैजिक् करोति खलु, मायावी ऐन्द्रजालिकः भवति। सः एतादृशं पत्रं स्वीकृत्य किञ्चित् मन्त्रदण्डमपि स्वीकृत्य किमपि कृत्वा प्रदर्शयति। तदा तत्र 200 रूप्यकाणां नोट् भवति अथवा 500 रूप्यकाणां नोट् भवति। केवलं पत्रमेव सर्वान् प्रदर्शयति, केवलं पत्रमस्ति, तत्रापि किमपि मुद्रितमपि नास्ति।
तादृशं पत्रम् एतावत् स्वीकृत्य एवम् एकदा सर्वान् प्रदर्शयति, अनन्तरं तदेव स्वीकरोति, स्वीयं वस्त्रम् एवं करोति, कृत्वा मन्त्रं करोति, प्रदर्शयति, सर्वं धनं भवति। अत्र धनं सर्वैः दृश्यते, अनन्तरं किञ्चित् कालानन्तरं पुनः तदेव दृश्यते, धनं न दृश्यते। इदञ्च मिथ्यासृष्टिः। अत्र म्याजिक् इत्यस्य यद् तत्तु मिथ्यासृष्टिः, सत्यसृष्टिः न। केवलम् अन्यैः दृश्यते, तेन तु तत् पत्ररूपेणैव दृश्यते। तत्र भ्रान्तिः अन्येषु जायते। माया, माया नाम परव्यामोहकरी माया, परेषां व्यामोहः भवति तेन, सा माया इत्युच्यते। परमात्मा यदि एवं माया सृष्टिं वितनुते, सृष्टिः यदि माया, यत्र त्रिसर्गो मृषा, सृष्टिः मिथ्या नाम माया सृष्टिः इति यदि भवेत्, तर्हि परमात्मनः शक्तिः नास्ति इति भवति। यतः सत्यस्य सृष्टौ अशक्तः खलु मेजिशियन्, ऐन्द्रजालिकः सत्यस्य धनस्य सृष्टौ अशक्तः, तदर्थं मिथ्यासृष्टिं करोति। परमात्मा यदि जगदिदं सर्वं मिथ्या स्यात्, तेन सृष्टं जन्माद्यस्य यतः इत्यनेन तेन सृष्टिः उक्ता, सा सृष्टिः यदि मिथ्या स्यात् तर्हि सः असमर्थः स्यात्। सत्यसृष्टौ अशक्ता हि मिथ्यासृष्टिं वितन्वते, अयं तु सर्वशक्तः खलु, अतः निरस्तकुहकः। कुहकं नाम एतादृशमिथ्यासृष्टिकरणं, तादृशवञ्चनं, तादृशम् एतस्मिन् नास्ति। कथं तस्मिन् निरस्तकुहकत्वं? धाम्ना स्वेन, स्वेन धाम्ना, स्वेन सामर्थ्येन। धाम इत्यस्य सामर्थ्यम् इत्यर्थः, धाम इत्यस्य गृहम् इत्यर्थः, धाम इत्यस्य स्थानम् इत्यर्थः। अत्र धाम नाम सामर्थ्यं, स्वेन धाम्ना नाम स्वेन सामर्थ्येन। धाम्ना इति तृतीया विभक्ति एकवचनं। धाम धाम्नि धामनि धामानि, धाम धाम्नि धामनि धामानि, धाम्ना धामभ्यां धामभिः इति, राज्ञा राजभ्यां राजभिः इतिवत् धामन् शब्दः धाम्ना इति भवति। धाम्ना स्वेन, स्वेन स्वरूपभूतेन, धाम्ना सामर्थ्येन निरस्तकुहकः। एतस्मिन् वञ्चनादिकं नास्ति, मायासृष्टिः तेन न क्रियते। तादृशं सत्यं, तादृशं निर्दोषानन्दज्ञानस्वरूपं परं पूर्णं सर्वोत्तमं नारायणं धीमहि ध्यायेम इति प्रथमश्लोकस्य सारः। तथा च एकदा प्रथमश्लोकम् अन्वयानुसारेण अर्थं पश्यामः। जन्माद्यस्य यतः, अस्य यतः जन्मादि, अस्य प्रमाणप्रमितस्य जगतः, यतः यस्य सत्यनामकस्य परमात्मनः सकाशात्, जन्मादि उत्पत्ति स्थिति लय नियमन ज्ञान अज्ञान बंध मोक्षाख्यं जन्माद्यष्टकं यतः भवति। अपि च अन्वयात्, अन्वयः वेदः, वेद प्रमाणात् जन्मादि कारणत्वं यस्य सिद्ध्यति। अन्वयात् समन्वय उपक्रमोपसंहारादि रूप समन्वय रूप तात्पर्य लिंगेन वेदः यं जगज्जन्मादि कर्तारं प्रतिपादयति। इतरतश्च न केवलं वेदेन अन्यैः अपि प्रमाणैः यस्य जगज्जन्मादि कारणत्वं सेत्स्यति तं सत्यं परं धीमहि। स च अर्थेष्वभिज्ञः सर्वविषयकज्ञानवान् स्वराट् तस्य अपरः नियामकः नास्ति, स्वतन्त्रः स्वप्रकाशश्च। तेने ब्रह्म हृदा य आदिकवये, यः अयं सत्यनामकः परमात्मा आदिकवये आदिज्ञानिने चतुर्मुखाय ब्रह्म वेदस्य उपदेशं वेदं तेने उपदिदेश। यत्र त्रिसर्गो मृषा, यत्र यादृशे सत्यनामके परमात्मनि तद्विषये त्रिसर्गः त्रिविधसृष्टिः मृषा प्रयोजनरहिता। स च परमात्मा स्वेन धाम्ना स्वस्यैव सामर्थ्येन सदा सर्वस्मिन् काले निरस्तकुहकः दोषरहितः वञ्चनरहितः तादृशं सत्यं निर्दोषज्ञानानन्दस्वरूपं परं पूर्णं सर्वोत्तमं सर्वभिन्नं च परमात्मानं धीमहि ध्यायेम इति प्रथमश्लोकः। अयं मङ्गलश्लोकः केन रचितः इति प्रश्नः। वेदव्यासेन रचितः इति स्वीकर्तुं शक्यते। वेदव्यासरचितः श्लोकः इति।
इममेव श्लोकं सूतपुराणिकः मङ्गलश्लोकरूपेण वदति। शुकाचार्यः अपि इममेव श्लोकं मङ्गलश्लोकरूपेण वदति। अतः वेदव्यासरचितः अयं श्लोकः। अस्य भागवतस्य जय इति अपरं नाम अस्ति। यथा महाभारतस्य जय इति नाम, तद्वत् भागवतस्यापि जय, ततो जयमुदीरयेत् इति उत्तरत्र आगच्छति। अयं जयः इति स्पष्टं ज्ञायते कथमिति चेत्, जा इति शब्देन अस्य ग्रन्थस्य आरम्भः भवति। जन्माद्यस्य यतः इति ग्रन्थस्य समाप्तिः यकारे भवति। सुरऋषभाय नमः सनातनाय इति यकारे ग्रन्थसमाप्तिः भवति। जकारेण यकारपर्यन्तम् इत्युक्ते जय इत्यत्र एतस्य ग्रन्थस्य अन्तर्गतिः भवति इति सामान्यतः प्रथा वर्तते। जन्माद्यस्य यतोऽन्वयात् इत्यत्रापि तदेव उच्यते। जन्म आद्यस्य, जन्म नाम जन्म इति शब्दस्य, यः आद्यः नाम जकारः, तस्य यतः नाम यकारेण, अन्वयात् नाम समन्वयात् जयशब्दः निष्पद्यते। जन्माद्यस्य, जन्म इति शब्दस्य आद्यस्य नाम कस्य? जा इत्यस्य। अवगतः? जन्माद्यस्य यतोऽन्वयात् नूतनः अर्थः उच्यते। जन्माद्यस्य नाम जन्म इति शब्दस्य आद्यस्य। जन्म इति शब्दे आद्यः कः? जा। जन्म इति शब्दे आद्यः जा। जन्म इत्यत्र आद्यः शब्दः जकारः भवति। जन्म आद्यस्य नाम जन्म इति शब्दे आद्यस्य जस्य यतः, यतः नाम यकारेण इत्यर्थः। यतः अन्वयात्, यकारः यदा पूर्यते अन्वयः क्रियते जय इति भवति। एवमपि अर्थः भवितुमर्हति। अतः जय, जयप्रदः ग्रन्थः श्रीमद्भागवतः इति भागवतम् इति विशिष्टः विषयः। इदानीं प्रथमं श्लोकं प्रति गच्छामः। द्वितीयः श्लोकः अस्ति। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैः ईश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् इति द्वितीयः श्लोकः। सामान्यतः एकः ग्रन्थः प्रथमं परमात्मानं वन्दे इति आरभ्यते, नाम मङ्गलश्लोकः। तदनन्तरम् अस्मिन् ग्रन्थे अयं विषयः प्रतिपाद्यते इति विषयप्रयोजन अधिकारिसम्बन्धनिरूपणं क्रियते। अत्र ग्रन्थप्रतिपाद्यः विषयः अयम्, एतस्य अध्ययनेन प्रयोजनम् इदं भवति इति प्रयोजनम् एवं विषयश्च वक्तव्यः। विषयः प्रयोजनञ्च यदा उच्यते तदा अस्य अयम् अधिकारी इति जानाति। इदानीम् आयुर्वेदग्रन्थः आरभ्यते। अत्र अस्माभिः रोगनिवारणक्रमः निरूप्यते इति प्रथमतः विषयः उच्यते। रोगनिवृत्तिरूपं फलमपि उच्यते। तत्र आरोग्यशाली पुरुषः कदाचित् न प्रवर्तते, मम तु नेदम् अपेक्षितमिति सः न प्रवर्तेत। अनारोग्यशीलः तत्र प्रवर्तते। एवम् अन्यः ग्रन्थः स्यूत अथवा पाककुतूहलम् इति ग्रन्थः भवति। पाककुतूहलग्रन्थे कथं पाकः कर्तव्यः, रसं कथं, क्वथितं कथं, उपदंशः कथं कर्तव्यः, तक्रदध्यादिनिर्माणस्वरूपं कथं, घृतं कथं परिमलितं यथा स्यात् तथा कथं निर्मातव्यम् इत्यादि सर्वे विषयाः पाककुतूहले ग्रन्थे वर्तन्ते। बालः ब्रह्मचारी तत्र नैव प्रवर्तते, मम तु ते सर्वे परिवेशयन्ति, अहं भोजनं करोमि, अयं ग्रन्थः मम नापेक्षितः। तथा च विषयः प्रथमतः उच्यते चेत् अत्र एषः विषयः प्रतिपाद्यते इत्युक्ते तदा अधिकारी तत्र प्रवर्तते। एतदर्थं तत्र विषयः उच्यते। श्रीमद्भागवते प्रतिपाद्यं किं? धर्मः। अत्र धर्मः प्रतिपाद्यते। तथा च भागवतस्य प्रतिपाद्यो नाम इदानीम् प्रतिपादनम् इत्युक्ते विशदीकरणं, प्रतिपादनं नरेटिङ्ग्, विवरणं दीयते तस्य। प्रतिपाद्यः नाम कः विषयः तत्र उच्यते सः प्रतिपाद्यः भवति। इदानीम् आयुर्वेदप्रतिपाद्यं किम्? औषधम्। एवं महाभारतप्रतिपाद्यं किं? कुरुपाण्डवकथा, कुरुपाण्डवानां युद्धं महाभारतप्रतिपाद्यं। रामायणप्रतिपाद्यं किं? सीतायाः चरितम् अथवा रामस्य चरणम्।
एवं नाम प्रतिपाद्यं नाम तत्र मुख्यतः कः विषयः उच्यते सः प्रतिपाद्यः भवति। वेदत्रयप्रतिपाद्यः कः? नारायणः। अथवा कर्मकाण्डप्रतिपाद्यं किं? कर्म। ब्रह्मकाण्ड उपनिषत्प्रतिपाद्यं किं? ब्रह्म। एवं प्रतिपाद्यो नाम तत्र कः उच्यते सः प्रतिपाद्यः भवति। इदानीम् अत्र भागवते किं प्रतिपाद्यते? धर्मः प्रतिपाद्यते। तत्र धर्मः इत्युक्ते इदानीं वैश्यस्य धर्मः अस्ति कः? कृषिवाणिज्यादिधर्मः। क्षत्रियस्य धर्मः वर्तते युद्धं। ब्राह्मणस्य धर्मः वर्तते तपः, सत्यवचनं, दया इत्यादि। अत्र कः धर्मः उच्यते? धर्मः इत्युक्ते पतिव्रतायाः धर्मः भवति, बालकः ब्रह्मचारिणः धर्मः भवति, गृहस्थानां धर्मः भवति, सन्यासिनां धर्मः भवति। धर्माः अनेके भवन्ति खलु। तेषाम् इदानीं ब्रह्मचारिणः धर्मः गृहस्थस्य धर्मः न भवति, गृहस्थस्य धर्मः ब्रह्मचारिणः धर्मः न भवति। अत्र कः धर्मः प्रतिपाद्यते इति चेत् प्रोज्झितकैतवः धर्मः प्रतिपाद्यते। धर्मः प्रोज्झितकैतवः। कैतवं नाम वञ्चनं, कितवः नाम वञ्चकः। कैतवं, कितवस्य भावः कैतवं। कैतवं नाम वञ्चनम् इत्यर्थः। प्रोज्झितं नाम त्यक्तम्, उज्झ उत्सर्गे इति धातुः। प्रोज्झितकैतवः नाम यस्मिन् वञ्चनं नास्ति तादृशो धर्मः अत्र प्रतिपाद्यते। प्रोज्झितकैतवः धर्मः। यत्र धर्मे केवलं प्रदर्शनं नास्ति, वास्तवो धर्मः, सः धर्मः अत्र प्रतिपाद्यते। तर्हि कैतवयुतधर्मः, प्रोज्झितकैतवः धर्मः इति धर्मः द्विविधः। कैतवयुतो धर्मः नाम सकामधर्मः, प्रोज्झितकैतवधर्मः नाम निष्कामकर्म। कर्म द्विविधं, सकामकर्म, निष्कामकर्म। इदं प्राप्यताम् इति अनेकेषाम् उद्देशेन कर्म क्रियते चेत् सः धर्म एव। इदानीं सत्यनारायणपूजा इति भवति, अथवा कोऽपि होमविशेषः भवति। तत्र होमविशेषः कुतः इति चेत् धनकनकवस्तुवाहनादिसमस्तसम्पदभिवृद्ध्यर्थं, पुत्रपौत्राद्यविच्छिन्नसन्ततिप्राप्त्यर्थम्, एवम् अनिष्टनिवृत्त्यर्थं, ग्रहचारदोषपरिहारार्थम् इत्यादि अनिष्टनिवृत्त्यर्थम्, इष्टप्राप्त्यर्थम् इति कृत्वा यदि कर्म क्रियते तर्हि सकामकर्म तत् धर्म एव। सोऽपि तादृशयज्ञोऽपि धर्म एव, परन्तु सकामधर्म। अतः प्रोज्झितकैतवधर्मः न भवति सः। कुत चेत् देवस्य प्रीतिः तत्र उद्देश्यं नास्ति, एतस्य प्राप्तिः उद्देश्यमस्ति। स्वयं प्राप्त्यर्थं कर्म करोति चेत्, कामनया कर्म करोति चेत्, सकामकर्म भवति चेत् तत् कैतवः धर्मः भवति। प्रोज्झितकैतवो धर्मः भगवत्प्रीत्यर्थं कर्म। इदानीं समग्रं भूतलं परमात्मनः राज्यम्। अत्र राज्ये वयं प्रजाः, अयं परमात्मा राजा वर्तते। राज्ञः कान्स्टिट्यूशन् वर्तते, संविधानं वर्तते। किं? श्रुतिस्मृति हरे राज्ञे, श्रुतिः स्मृतिश्च भगवतः आज्ञे वर्तते। तादृश आज्ञायाः धारणं प्रजानां कर्तव्यं भवति। यदि प्रजाः तादृशं कर्म न कुर्युः तर्हि तेषां तु दण्डनं भवितुमर्हति। अतः यदा तेन यः आदेशः दत्तः सः पाल्यते चेत् सः प्रीणाति। तथा च अस्माभिः प्रतिदिनं सन्ध्यावन्दनं कर्तव्यं, सत्यं वद, धर्मं चर, स्वाध्यायप्रवचनाभ्यां मा प्रमदः, देवपितृकार्याभ्यां न प्रमदितव्यम् इत्यादि श्रुतिः अस्ति। तादृशश्रुतिः किमर्थम् अस्माभिः अनुष्ठीयते? तस्य आज्ञा वर्तते। आज्ञाकरणेन सः प्रीणाति, तावदेव। एतेन करणेन मम पुत्रपौत्रादिसम्पदभिवृद्धिः एतदर्थं न, तेन आदिष्टमस्ति करोमि, तस्य आदेशः पाल्यते मया, एतावदेव। तथा च भगवत्प्रीत्यर्थं कर्म कर्तव्यं, स्वात्मोद्देशेन ऐहिकफलप्राप्त्यर्थं कर्म न कर्तव्यं। कर्म यदि ऐहिकफलप्राप्त्यर्थं भवति तर्हि तत् कैतवधर्मः भवति। निष्कामनया भगवत्प्रीत्यर्थं कर्म क्रियते चेत् तत् प्रोज्झितकैतवं कर्म भवति, प्रोज्झितकैतवः धर्मः भवति। अतः प्रोज्झितकैतवः धर्मः अत्र प्रतिपाद्यते। परन्तु सर्वेपि कीदृशं धर्मं वाञ्छन्ति
सर्वेपि ऐहिकं फलं यः धर्मः ददाति तादृशं धर्ममेव वाञ्छन्ति। इदानीं सत्यनारायणपूजा इति तत्र तत्र बहुपदेशेषु भवति। कुतः चेत् तस्य अनुष्ठानेन तादृशं फलं भवति इति फलस्तुतिरस्ति। तत्र वेङ्कटेशस्तोत्रमित्यस्ति, सर्वेपि पठन्ति। कुतः चेत् तत्र फलस्तुतिः विशिष्य बद्धो मुच्येत बन्धनात्, यद्यदिष्टतमं लोके तत्तत् प्राप्नोति न असंशयः इत्यादि तस्य फलप्राप्तिविशेषः भवति इति यत्र भवति तादृशं कर्म एव जनाः अनुतिष्ठन्ति। अत्र किमर्थं भवद्भिः प्रोज्झितकेतवः धर्मः उच्यते? एतेन यः कोऽपि न अनुतिष्ठति खलु इदमम् इति चेत्, वयं प्रपञ्चे द्विविधाः जनाः भवन्ति। केवलं स्वार्थचिन्तकाः, अपि च भगवच्चिन्तकाः। ये भगवच्चिन्तकाः ते निर्मत्सराः भवन्ति, सन्तः भवन्ति। निर्मत्सराणां सतां कृते अयं प्रोज्झितकेतवः धर्मः अस्माभिः उपदिश्यते। निर्मत्सराः सन्तः, ननु भोः सन्तः इत्युक्ते निर्मत्सराः एव भवन्ति। किमर्थं निर्मत्सराणां सताम् इत्युच्यते इति चेत्, सतामपि मत्सरः क्वचित् भवति। मत्सरः नाम अप्रीतिर्मद्वशो नायम् इति मत्सर उच्यते। मत्सरशब्दस्य अर्थः कः? असूया इति अर्थः। असूया अन्या, मत्सरः अन्यः। असूया नाम दोषः। सः महद्गृहं निर्माति, मम गृहम् अल्पमस्ति, तदा तस्य विषये तस्य असूया जायते। दुर्योधनस्य भीमविषये असूया आसीत्। मत्सरः नाम तादृश एव, मद्वशः अयं न भवति इति अप्रीतिः। मम वशः सः न भवति, अहं यथा वदामि तथा सः न करोति इति भावः भवति खलु, सः मत्सरः। अयं च मत्सरः गुरोः शिष्यविषयेपि भवति। गुरोः शिष्यविषये मदुक्तक्रमेण सः मदुक्तं न पालयति इति एषः मत्सरः। असूया नाम एतस्य तावदस्ति, मयि नास्ति, मयि नास्ति इति चिन्तनम् असूया। अतः तस्मिन् तावदस्ति, सः मत्तः न्यूनः यथा भवेत् तथा करोमि इति चिन्ता भवति, एषा असूया। स्पर्धा इति अपरा अस्ति। स्पर्धा इदानीं विद्यार्थिषु एकः 90% स्वीकरोति, अपरः 20% अथवा 80% स्वीकरोति। 80% यः स्वीकरोति सः 90% यस्य अस्ति तं प्रति स्पर्धते, स्पर्धां करोति। अत्र असूया नास्ति तस्य। असूया कीदृशी भवति? अहं 80 स्वीकरोमि खलु, तस्यापि आगामिन्यां परीक्षायां 80 एव भवेत्, अधिकं न भवेत् इति यदि चिन्तनं भवति तर्हि असूया भवति। तस्य 90 आगतं खलु, आगामिन्यां परीक्षायां ममापि 90 भवेत् इति चिन्ता क्रियते चेत् स्पर्धा भवति। स्पर्धा अन्या, सात्विकी स्पर्धा, तामसी असूया। एवम् असूयास्पर्धयोः भेदः वर्तते। असूयायाम् अन्यस्य अधःपातनम् उद्देश्यं भवति, स्पर्धायां स्वस्य उत्कर्षः उद्देश्यः भवति इति भेदः वर्तते। मत्सरः इत्यत्र तु मदुक्तक्रमेण तेन स्थातव्यम् इति भावः भवति, गर्वः भवति। अहं गुरुः, अहं पतिः, सा पत्नी। पत्नी चेत् मदुक्तक्रमेण तिष्ठेत्, यदि न तिष्ठति तर्हि मत्सरः भवति। एषः मत्सरः इति शब्देन उच्यते। इदानीं अर्जुनस्य एकलव्यविषये मत्सरः, अर्जुनस्य एकलव्यविषये मत्सरः आगतः। अयं मत्सरः सज्जनस्य आगतः, सज्जनः खलु अयम् अर्जुनः। तथा च मत्सरः येषु नास्ति तादृशानां निर्मत्सराणां सताम्। सताम् इत्यनेनैव निर्मत्सरत्वं ज्ञायते। पुनः निर्मत्सराणाम् इति कुतः इति चेत् सज्जनानामपि कदाचित् मत्सरः जायते। किम्? इदानीं स्कान्दपुराणमस्ति, विष्णुपुराणमस्ति, हरिवंशपुराणमस्ति, तत्र अविद्यमानम् अत्र किं भवति? इदं मास्तु भागवतम् इति कदाचित् कस्यचित् मत्सरः आगच्छेत्। तादृशमत्सरेण सः भागवतं न पठेत्। तदर्थमुच्यते निर्मत्सराणां सताम्। येषाम् अन्यस्य अध्ययनानन्तरमपि भगवद्विषये विद्यमानः अन्यः यः कोऽपि ग्रन्थः मया अध्येतव्यः इत्यादृशनिर्मत्सरस्थितिः येषु भवति, तेषां सज्जनानां कृते अत्र श्रीमद्भागवते महामनुकृते अस्मिन् श्रीमद्भागवते धर्मः प्रोज्झितकेतवः प्रतिपाद्यते। तथा च के अत्र अधिकारिणः? निर्मत्सराः सन्तः अत्र अधिकारिणः। प्रतिपाद्यः विषयः कः?
प्रोज्झितकेतवः धर्मः अत्र प्रतिपाद्यः विषयः। धर्मप्रोज्झितकेतवः अत्र नाम श्रीमद्भागवते अत्र परमः सः भगवद्विषयः। परमः प्रोज्झितकेतवः धर्मः, परमः नाम परमात्मविषयकः। तादृशः निर्मत्सराणां सतां ये निर्मत्सराः सन्तः वर्तन्ते तेषां कृते किमस्ति धर्मप्रोज्झितकेतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। इदानीं प्रतिपाद्यः प्रोज्झितकेतवः धर्मः एकः, द्वितीयः अत्र प्रतिपाद्यः वर्तते। कः? तेन प्रोज्झितकेतवेन धर्मेण प्राप्यः कः? परमात्मा। तादृशः परमात्मा अपि अत्र प्रतिपाद्यः। तथा च साधनमपि प्रतिपाद्यं, साध्यमपि प्रतिपाद्यं। साधनं धर्मः, साध्यः परमात्मा। एतेन साधनं नाम उपरि गमनाय रथ्य रोड् मार्गः, मार्गेण डेस्टिनेशन् भवति खलु साध्यं गतिः परागतिः भवेत् खलु। तादृशं किं वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रयोन्मूलनम्। वास्तवं वस्तु अत्र वेद्यं। वास्तवं वस्तु इत्युक्ते परमात्मा इत्यर्थः। वास्तवं वस्तु, वस्तु नाम वसनात् वस्तु, सर्वत्र वसति इति कृत्वा परमात्मा वस्तु इति शब्देन कथ्यते। वस्तु नाम वसनात्, सर्वत्र वासः। अणुरेणुतृणकाष्ठं सः प्रविशति खलु, सर्वान्तर्यामी। तत् सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् इति तैत्तिरीयोपनिषदि उच्यते। सर्वं सृष्ट्वा तस्य अन्तः अयं प्रविशति, अतः सर्वत्र वसति इति अयं परमात्मा वस्तु। तच्च वस्तु वास्तवं। वास्तवम् इत्युक्ते तत्र आरोपितं किमपि नास्ति, सर्वं प्रकाशमयं, सर्वं निर्दुष्टम्। इदानीम् अस्मासु रूपमस्ति, अस्मासु ज्ञानमस्ति, अस्मासु इच्छा अस्ति, अस्मासु शक्तिरस्ति। एषा शक्तिः एतद्रूपं सर्वं निर्दुष्टं न, यतः एतद्रूपं प्राकृतं रूपं। प्राकृतं च रूपं क्षणक्षणेन व्यत्यासः भवति। भगवतः रूपं तावत् अप्राकृतं रूपम्, अतः तत्र दोषो नास्ति। प्राकृतं यद्यद्रूपं तत्सर्वं नश्यति, तत्सर्वं विकारताम् आयाति, अतः अतीतं च दुष्टं रूपं। तादृशो दोषः, प्राकृतत्वरूपो दोषः भगवतः रूपे, भगवतः सौन्दर्ये, भगवतः औदार्ये, भगवतः अवयवेषु कुत्रापि नास्ति। अत्र शक्तिरस्ति, परन्तु पराधीना शक्तिः, अस्मदधीना नास्ति एषा शक्तिः। अपि च अल्पीयसी शक्तिः। भगवती शक्तिरस्ति, स्वतन्त्रा शक्तिः, अपि च पूर्णा शक्तिः। अतः तत्र यत्र कुत्रापि दोषः नास्ति, अतः तद्वस्तु वास्तवम्। इदम् अवास्तवम् इत्युक्ते इदं सर्वं मिथ्या इति नार्थः। एतत्तु तादृशं न, अप्राकृतं निर्दुष्टं नास्ति, तत्तु केवलं वास्तवं वस्तु वर्तते। वेद्यं वास्तवं वस्तु, तादृशं वास्तवं वस्तु अत्र वेद्यं। वेद्यं नाम ज्ञाप्यम्, एतेन ज्ञेयम् इत्यर्थः। तच्च वस्तु परमात्मा शिवदं। शिवदं नाम मङ्गलं ददाति। श्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् इति अमरकोशः। श्वः श्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् इत्यादि पर्यायपदानि। अतः शिवं नाम मङ्गलं। शिवं ददाति इति शिवदं। वस्तु इति नपुंसकलिङ्गे शब्दः, तदर्थं शिवदम् इति नपुंसकलिङ्गे अस्ति। मङ्गलं ददाति, निःश्रेयसं ददाति, तादृशं वास्तवं वस्तु। तच्च तापत्रयोन्मूलं, केवलम् अभीष्टं प्रददाति न, अनिष्टं निवर्तयति, तापत्रयस्य उन्मूलनं करोति। तापत्रयं नाम आध्यात्मिक, आदिभौतिक, आदिदैविक इति तापत्रयम्। एतच्च तापत्रयमपि एतेन उन्मूलितं भवति, एतेन वास्तववस्तुना अर्थात् परमात्मना उन्मूलितं भवति। तादृशं दोषनिवर्तकम्, इष्टप्रापकं वास्तवं यद्वस्तु वर्तते तादृशम् अत्र वेद्यम् अस्मिन् ग्रन्थे ज्ञायते। समग्रभागवते अधीते सति तादृशः परमात्मा अस्माभिः विज्ञायते। अपि च तादृशपरमात्मनः प्राप्त्यर्थं निरस्तकुहकं धर्म अथवा प्रोज्झितकेतवः धर्मः अपि अस्मिन् ग्रन्थे प्रतिपाद्यते, तदपि अस्माभिः विज्ञायते। तथा च भगवतः प्राप्त्यर्थं मार्गः, तथा भगवतः प्राप्तिभूतः प्राप्त्यः परमात्मा अपि अस्मिन् ग्रन्थे प्रतिपाद्यते।
धर्म प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शुभदं शुभदम् इति पाठान्तरं शुभदं तापत्रयोन्मूलनं श्रीमद्भागवते ज्ञायते खलु श्रीमद्भागवते महामुनिकृते वेदव्यासकृते श्रीमद्भागवते किं वा अपरैः एतादृशे पुराणे विद्यमाने अपरैः नाम अन्यैः ग्रन्थैः कुमारसम्भव रघुवंशप्रभृतिभिः किं प्रयोजनमस्ति एतेन अलं तादृशकाव्यादिकं मास्तु इत्यर्थः किं वा अपरैः ईश्वरः सद्यो हृद्यवरुध्यतेऽत्र परमः अत्र यस्मिन् ग्रन्थे पठ्यमाने सः परमात्मा ईश्वरः नारायणः सः हृदि सद्यः अवरुध्यते तदा एव परमात्मा अन्तः आविर्भवति अवरुध्यते नाम बध्यते इत्यर्थः परमात्मनः अवरोधः क्रियते अत्र परमात्मा तिष्ठति शुश्रूषुभिः ये भागवतस्य श्रोतारः श्रोतुम् इच्छवः भवन्ति तैः तत्क्षणात् तस्मिन्नेव क्षणे सद्यः पुनः श्रवणमात्रेण भगवान् परमात्मा अत्र हृदये सर्वैः बद्धः भवति नाम ध्यानविषयी भवति अतः परमात्मनः अन्तः मनसि प्रकाशनं श्रीमद्भागवतस्य श्रवणेन शुश्रूषया भवितुमर्हति अतः तादृशः ग्रन्थः श्रीमद्भागवतम् इति द्वितीयश्लोकस्य अभिप्रायः यदि अत्र स्पष्टं न जातं तर्हि श्वः पुनः कृतिनः शुश्रूषवः इत्युक्ते श्रोतुम् इच्छवः ये भागवतं श्रोतुम् इच्छन्ति ते शुश्रूषवः इति वदन्ति ज्ञातुम् इच्छवः जिज्ञासवः द्रष्टुम् इच्छवः दिदृक्षवः गन्तुम् इच्छवः जिगमिषवः गृहीतुम् इच्छवः जिगृक्षवः भोक्तुम् इच्छवः बुभुक्षवः पातुम् इच्छवः पिपासवः अयं पिपासुः वयं पिपासवः एवं श्रोतुम् इच्छवः शुश्रूषवः श्रोतुम् इच्छवः ये भागवतश्रवणे इच्छावन्तः तादृशैः नाम ये शृण्वन्ति इत्यर्थः ये भागवतं शृण्वन्ति तादृशैः धन्यैः कृतिभिः तत्क्षणात् हृदि परमात्मा सद्यः अवरुध्यते तत्र प्रकटः भवति कृति नाम परमात्मा कृति नाम धन्यः धन्यः फर्चून् यस्मिन् वर्तते सः पुण्यशाली कृति धन्यः इत्यादि शब्दाः समानार्थाः पुण्यशाली महाभागः भाग्यशाली इति शुश्रूषशब्दस्य सः अर्थः नास्ति शुश्रूषशब्दस्य अर्थद्वयमस्ति एकं श्रोतुम् इच्छा यस्य अस्ति सः शुश्रूषुः अपि च शुश्रूषां सेवां कर्तुं यः इच्छति सः शुश्रूषुः शिष्यः गुरुशुश्रूषां करोति नाम गुरोः शुश्रूषुः भवति शिष्यः नाम सेवां करोति इत्यर्थः वैद्यः रोगिणां शुश्रूषां करोति सः शुश्रूषुः वैद्यः नाम शुश्रूषा नाम सेवा अत्र तु शुश्रूषुभिः नाम श्रोतुम् इच्छवः इत्यर्थः अत्र स्थगयामः धन्यवादः समीचीनम्